नारायणं नमस्कृत्य देवीं त्रिभुवनेश्वरीं गोसावित्रीं प्रवक्ष्यामि व्यासेनोक्तं सनातनीं। यस्य श्रवणमात्रेण सर्वपापैः प्रमुच्यते। गवां निःश्वसितं वेदाः सषडङ्गपदक्रमाः। शिक्षा व्याकरणं छन्दो निरुक्तं ज्योतिषं तथा। एतासामग्रशृङ्गेषु इन्द्रविष्णुः स्वयं स्थितो। शिरो ब्रह्मा गुरुः स्कन्धे ललाटे वृषभध्वजः। कर्णयोरश्विनो देवो चक्षुषो शशिभास्करो। दन्त्रेषु मरुतो देवा जिह्वायां च सरस्वती। कण्ठे च वरुणो देवो हृदये हव्यवाहनः।